वैदिक संस्कृति में केवल मैं ही गुरुकुल में नहीं पढ़ा, अपितु मैं अपने बच्चों को भी गुरुकुलीय प्रणाली में तैयार किया है। और ये आवाज़ आप सुन रहे हैं पंडित महेंद्र पाल आर्य। मैं ही नहीं अपितु मैंने अपने बच्चों को भी इसी प्रकार से तैयार किया है। ईश्वर विषय में मेरी बेटी क्या बोल रही है, आप लोग उसे जानिए और सुनिए, समझिए। ईश्वर को लोग जानने का प्रयास नहीं किया है। इस ईश्वर को पिता कहते हैं, मानव कहलाकर भी वो पिता को नहीं जान पाया। इसीलिए आप लोगों से प्रार्थना है कि ये व्याख्यान पूरा संस्कृत में ही है। ऋषि दयानंद के सत्याप्रकाश और ऋग्वेद आदि भाष्य भूमिका के अनुसार ईश्वर का परिचय क्या कराया है ऋषि ने, मेरी बेटी के मुखारबिंद से सुनिए। धन्यवाद के साथ महेंद्र पाल आर्य। सभी विद्वद्गणों को मेरा नमस्कार। आजकल ईश्वर के नाम से मानव समाज में जो भ्रांतियाँ फैली हैं, यह बहुत दुखद की बात है कि हम मानव कहलाकर ईश्वर को नहीं जानते और अपने मनमानी तरीके से जो मन में आया उसे ही ईश्वर मानने लगे हैं। जबकि वेदानुसार मानव समाज के लिए उपदेशित है ऋग्वेद में, त्वं हिनः पिता वसो त्वं माता शतक्रतो बभूविथा अथाते सुम्नमीमहे। अर्थात हे ईश्वर, आप ही हमारे पिता हो, आप ही हमारे माता हो, आप ही इस सृष्टि के संचालक हैं। तात्पर्य यह है कि जो वस्तु जैसी है उसको वैसा ही जानना एवं मानना मानवता का परम धर्म है। मैं आप सभी के समक्ष ईश्वर का अस्तित्व अथवा ईश्वर का स्वरूप क्या है, इसी विषय पर संस्कृत भाषा में बताना चाहूँगी। अद्याहं भवतां समक्षे ईश्वरस्य स्वरूपम् इति विषयमधिकृत्य वक्तुम् इहे। आदौ ईश्वरशब्दः इति शब्दं कथं साध्यते इत्युक्ते महाग्रन्थव्याकरणशास्त्रे ईशधातोः वरस्प्रत्यये कृते ईश्वरः इति शब्दं प्रतिपाद्यते। ईश्वरस्य नाम ईश्वरो वा अन्यनामान्यपि सन्ति इति शङ्कायां पातञ्जलयोगदर्शने ईश्वरस्य विषये उक्तवन्तः यत् तस्य वाचकः प्रणवः, अर्थात् ईश्वरः अथवा परमेश्वरः इत्युक्ते किं नाम प्रणवः इति पतञ्जलिः उक्तवन्तः। प्रणवः नाम ओङ्कारः इति ज्ञायते। वस्तुतः ओम् इत्यस्मिन् पदे अक्षरत्रयः सन्ति। यथा महर्षि दयानन्दकृत सत्यार्थप्रकाशः इति अन्यतमः ज्ञानात्मकग्रन्थः अस्ति, यस्मिन् महर्षिणा उक्तवन्तः यत् सम्पूर्णसृष्टिः अक्षरत्रयस्य उपरि आधारिता अस्ति इति मन्यन्ते। यथा अकार नाम अकारेण ईश्वरस्य बहवः नामानां विषये प्रतिपादितवन्तः। उकारेण हिरण्यगर्भ वायु तैजसादीनां विषये प्रतिपादितः। एवं च मकारेण ईश्वर आदित्य प्राग्यादिवाचकाः सन्ति। एतेषां वाचकः अस्ति ईश्वरः। अतः ज्ञायते यत् ईश्वरः नाम ओङ्कारः प्रणवश्च। ईश्वरस्य बहवः नामानि सन्ति यत् वेदादिशास्त्रेषु अपि दरीदृश्यते ज्ञायते च। यथा कैवल्योपनिषदि ईश्वरस्य नाम विषये उक्तः यत् स ब्रह्मा स विष्णुः स रुद्रः स शिवः सः अक्षरः सः परमः स्वराट् सः इन्द्रः सः कालाग्नि सः चन्द्रमाः। अर्थात् सः परमेश्वरः ब्रह्मा रुद्र विष्णुः परमविराट् इन्द्रः कालाग्निः चन्द्रमा च अस्ति। एतानि सर्वाणि ईश्वरस्य नामानि सन्ति। इतोपि ईश्वरस्य अन्यतमः नाम विराट् अपि अस्ति। विराट् इति पदं कथम् उत्पद्यते इत्युक्ते व्याकरणशास्त्रानुसारेण वि उपसर्गात् राज्रिदीप्तौ धातोः विराट् शब्दः इति सिद्ध्यति। अर्थात् यो विविधं नाम चराचरं जगत् राजयति प्रकाशयति सः विराट्। अग्नि इति शब्दम् अंचुगतिपूजनयोः धातोः अग्निः शब्दं सिद्ध्यति। ईश्वरः अर्थात् यः विशन्ति प्रविष्टानि सर्वाणि आकाशादीनि भूतानि यस्मिन्
यो वा आकाशादिषु सर्वेषु भूतेषु प्रविष्टः सः ईश्वरः नाम परमेश्वरः इति। एतत् सर्वं ज्ञानं व्याकरणशास्त्रपठनेनैव आगच्छति। एतेषां सर्वेषां विषयाणां प्रतिपादनस्य कारणम् एकमेव अस्ति यत् यः परमेश्वरः प्रणवः ओङ्कारः सृष्टिकर्ता अग्निः विराट् एतानि सर्वाणि नामानि एकस्यैव ईश्वरस्य नामानि सन्ति यः सम्पूर्णजगत्कर्ता अस्ति। यथा यः कोऽपि बालकः भवतु सः स्वजनानां कृते अन्यैः नामभिः सह ज्ञायते, परन्तु सः बालकः एक एव भवति, तस्य स्वरूपम् एकैव भवति, न तु भिन्नः। तथैव अत्रापि ज्ञायते यत् जनाः ईश्वरं भिन्नभिन्नरूपेण मन्यन्ते, तथापि सः एकैव अस्ति। अतः तद् ईश्वरं प्रणवनाम्ना स्वीकरणेन तस्य स्वरूपस्य ज्ञानं भवति इति। इतोपि ईश्वरस्य विषये बहुषु ग्रन्थेषु वेदेषु च प्राप्यते। सर्वम् अत्र ज्ञापनम् असाध्यमिति। ऋषिदयानन्दद्वारा प्रतिपादितग्रन्थेष्वपि ईश्वरस्य विषये स्पष्टीकरणं क्रियते यत् यथा सत्यार्थप्रकाशे एवं ऋग्वेदादिभाष्यभूमिकायां च वर्णनम् अस्ति। ऋषिदयानन्देन सम्पूर्णवेदानां प्रमाणानां दीयमानः ईश्वरस्य गुणानां वर्णनं कृतवन्तः। अतः मानवैः ईश्वरं सम्यक्तया ज्ञातव्यम्। स्वमनस्करूपेण ईश्वरस्य ज्ञानं मानवतायाः विरुद्धमस्ति। अन्तिमे एकमेव वाक्यं वच्मि यत् अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तमक्रतुः पश्यति वीतशोको धातुप्रसादान् महिमानम् आत्मनः। अर्थात् एतत् सर्वं विषयं संस्कृतभाषायां यद् उक्तवती तत्सर्वम् एकमेव विषयं प्रतिपाद्यते यत् ईश्वरः इत्युक्ते किम्, अर्थात ईश्वर क्या है। ईश्वर जो विराट है, जो कालाग्नि है, जो सूर्य है, जो चंद्रमा है, जो ब्रह्म है, वो सब क्या है, ईश्वर का ही नाम बताया गया है। धन्यवाद।